क्षीरोदन्वत्प्रदेशे शुचिमणिविलत्सत्सैकते मौक्तिकानाम् मालाक्लुप्तासनस्तः स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गाः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्देनः पुनुयादरनलिनगदा सङ्कपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वियदसुरनिलच्चन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोद्योर्मुखमपि दहनो यस्य वास्येयमद्भिः अन्तस्तं यस्व विश्वं सुरनरखगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारोक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनं अम्बुदश्यामं मायताक्षम् अलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यमामाभ्यं सहितं कृष्णमाश्रये। हरिः ओम्। అందరికీ కార్తీక మాస ఏకాదశి శుభాకాంక్షలు। ఆ స్వామి అమ్మవారు మనతో పాటుగా ఈ భూమి మీద ఉన్న సమస్త జీవరాశిని కూడా తన చల్లని నీడలు సదా కరుణించి కాపాడి రక్షించాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను। ఓం నమో నారాయణాయ। ఓం భగవతే వాసుదేవాయ। జై శ్రీరామ్। థ్యాంక్ యూ।